अयं परीक्षिते आगतानां मुनीनां सन्निधौ नमश्चकार प्रणतिततिं सह अकार्षीत् सुखोपविष्टेष्वत तेषु भूयः कृतप्रणामः सुचिकीर्षितं यत् विज्ञापयामास विविक्तचेताः उपस्थितोऽग्रे अर्घ्यगृहीतपाणिः सः इदानीं विज्ञापनार्थं पुनः कृतप्रणामः पुनः एकवारं तेषां कृते सः प्रणामं चकार अनन्तरं कृतप्रणामः सुखोपविष्टेषु तेषु भूयः कृतप्रणामः उपस्थितः उपस्थितः इति वर्तते उप इत्यस्य समीपे केषां समीपे ऋषीणां समीपे उपस्थितः अर्घ्यगृहीतपाणिः उपस्थितः कथम् उपस्थितः परीक्षित् अर्घ्यगृहीतपाणिः अत्र अर्घ्यशब्दः पूजापरः अतः ततश्च अर्घ्याय पूजार्थं गृहीतौ अंजलीकृतो पाणी येन सह सः अर्घ्यगृहीतपाणिः अर्घ्यगृहीतपाणिः सः तत्र ते सुखोपविष्टेषु तेषु कृतप्रणामः सन् भूयः कृतप्रणामः चिकीर्षितं यत् विज्ञापयामास स्वचिकीर्षितं यत् तद्विज्ञापयामास इति वर्तते अर्थात् तस्य मनसि यदासीत् तद् वक्तुं सः इदानीम् आरभत स्वेन कर्तुम् इष्टं तद् येभ्यः विज्ञापयामास इत्यर्थः किं कर्तुम् इष्टमस्ति तत् एतेभ्यः सः विज्ञापयामास इत्यर्थः ऋषीणाम् अग्रे अर्घ्यगृहीतपाणिः सः विज्ञापयामास विविक्तचेताः इत्यपि वर्तते विविक्तचेताः इत्यस्य अर्थः कः विविक्तचेताः इत्यस्य सः तस्य मनसि चित्ते किमपि नास्ति इदानीं सर्वेष्वपि वस्तुषु वैराग्यं प्राप्तवान् सः अतः विविक्तं चेतः यस्य सः विविक्तचेताः सः तादृशः राजा इदानीं विज्ञापयामास किं विज्ञापयामास उत्तरत्र उच्यते राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानाम् अनुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचम् आराद्विसृष्टं बत गर्ह्यकर्म इदानीं सः वदति सः किं वदति इदानीम् अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः महत्तमैः अर्थात् महापुरुषैः अनुग्रहणीयं शीलं येषां ते तादृशाः भवन्तः यूयम् अतः महत्तमैः महापुरुषैः अनुग्रहणीयस्वभावाः के राजानः महत्तमानुग्रहणीयशीलाः वयं नृपाणां मध्ये वयं धन्यतमाः अतः नृपाणां मध्ये वयं पुनः इदानीं धन्यतमाः यतः महत्तमानां पूज्यानाम् अनुग्रह आकाङ्क्षिणः वयं सर्वे राजानः एवं न भवन्ति महत्तमानाम् अनुग्रहं नेच्छन्ति कदाचित् परन्तु वयं पुनः महत्तमानुग्रहणीयशीलाः अहो वयं धन्यतमाः नृपाणां मध्ये महत्तमैः इत्यस्य तमप्रत्ययः वर्तते
अत्यन्तं महान्तः महत्तमाः तैः महत्तमैः महान् महत्तरः महत्तमः तरप्रत्ययः अनन्तरं तमपु प्रत्ययः एवञ्च महतः महत्तराणाम् आधिक्यं महत्तरेभ्यः महत्तमानां पूज्यत्वम् अतः महत्तमैः अतिशयेन महद्भिः अनुग्रहणीयं शीलं वृत्तं येषां ते तादृशाः वयम् कुतः इति चेत् गर्ह्यकर्मणाम् इतरेषां राज्ञाम् इदं दुर्लभम् अतः इतरेषु गर्ह्यकर्मणाम् इतरेषां राज्ञाम् अयं स्वभावः कदापि मनसि नावतरति परन्तु वयं धन्यतमाः अस्माकं मनसि भवद्भिः अनुग्रहः स्वीकरणीयः इति इच्छा वर्तते अतः तदुच्यते गर्ह्यं निन्द्यं कर्म यस्य तद् राज्ञां कुलं ब्रह्मद्रोहि राजकुलं तदेव उच्यते राज्ञां गर्ह्यकर्म राज्ञां कुलं तत्र अन्वयः निन्द्यं कर्म यस्य तत् गर्ह्यकर्म किं गर्ह्यकर्म किं राज्ञां कुलं केचित् राजानः वर्तन्ते ते पुनः गर्ह्यं यत्कर्म वर्तते निन्दितं यत्कर्म वर्तते तदनुसरणशीलाः वर्तन्ते न वयं तादृशाः पाण्डवाः पाण्डवेयाः ब्राह्मण पादशौचम् आरात् विसृष्टम् अनन्तरम् उच्यते महत्तमैः ब्राह्मणपादशौचात् ब्राह्मणानां पादप्रक्षालन उदकं यस्मिन् स्थले तस्मात् तदपेक्षया आरात् दूरात् विसृष्टं क्षिप्तवन्तम् अर्थात् दूरात् उच्छिष्ट विण्मूत्र पादाम्बसि समुत्सृजेत् इति वचनात् दूरे दूरे तावत् पादप्रक्षालनोदकं महत्तमैः विसर्ज्यते ततोपि दूरादेव गर्ह्यकं राजकुलं विसृष्टम् तदेव उच्यते पादप्रक्षालनोदकं दूरे तदुच्यते ब्राह्मणापदे ब्राह्मणा पादशौचम् आरात् विसृष्टम् ब्राह्मणपादशौचम् आरात् विसृष्टम् बहुदूरादेव ब्राह्मणपादशौचं विसृष्टं तैः अतः गर्ह्यं कर्म तत् राज्ञां कुलम् इति अत्र उक्तम् पुनः एकवारं वदामि वयं नृपाणां मध्ये वयं धन्यतमाः कुतः महापुरुषैः अनुग्रहणीयस्वभावाः वयम् अतः वयं राज्ञां मध्ये वयं धन्यतमाः अहो अस्मद्भागधेयम् इत्यर्थः अस्माकं भाग्यमेतत् अयं स्वभावः अस्मान् आवृतो वर्तते अतः कुतः राज्ञां कुलं किञ्चित् राज्ञां कुलं वर्तते तद्गर्ह्यकर्म निन्द्यकर्म निन्द्यकर्म अर्थात् निन्द्यमानं यत्कर्म वर्तते तादृशकर्म युक्तं राज्ञां कुलमपि वर्तते तादृशं येन राजकुलेन ब्राह्मणपादशौचम् आरात् दूरात् विसृष्टम् अर्थात् ब्राह्मणपादशौचं ब्राह्मणपादप्रक्षालनादिकं ते राजानः कदापि न कुर्वन्ति तादृशराजानः वर्तन्ते न वयं तेषु मध्ये भवामः वयं पुनः ब्राह्मणपादप्रक्षालनादिषु वयं पुनः व्यग्राः तत्रैव निक्षिप्तमना
वयम् अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपाद शौचं बत गर्ह्यकर्म किञ्चित् राजकुलं वर्तते तत् गर्ह्यकर्म कुर्वन्ति तस्मिन् राजकुले ये राजानः भवन्ति ते सर्वदा गर्ह्यं कर्म कुर्वन्ति अपि च ब्राह्मणपादशौचादिकं ते कदापि न कुर्वन्ति आरात् विसृष्टं बहुदूरादेव विसृष्टं दूरात् उच्छिष्ट विण्मूत्र पादाम्बसि समुत्सृजेत् इति वचनात् क्षिप्तवन्तम् इति तत्र उच्यते। इदानीम् अयं भावः एवं भवति दूरात् दूरात् अर्थात् आरात् विसृष्टम् इति वर्तते। आरात् इत्यस्य दूरात् इत्यर्थः। उच्छिष्ट विट् मूत्र पादाम्भसि समुत्सृजेत् इति वचनं वर्तते। दूरे तावत् पादप्रक्षालनोदकं महत्तमैः विसर्ज्यते। राजकुलं विसृष्टं स्थापितम् इत्यनुक्त्वा विसृष्टम् इति वचनेन तत्रापि स्थातुम् अयोग्यम् इति अस्माकं गम्यते। गर्ह्यकर्मणोऽपि वयं न एतादृशाः किन्तु महत्तमानुग्रहणीयशीलाः जाताः अतः धन्याः वयम् अहो अस्मद्भाग्यम् इत्यर्थः। ब्राह्मणपादशौचम् इति ब्राह्मणपादशौचम् इत्येव वर्तते। इति पाठे यैः ब्राह्मणपादप्रक्षालनं न कृतं तान् निन्दयति इति अवतारिका। अतः येन राजकुलेन ब्राह्मणपादशौचं ब्राह्मणपादप्रक्षालनोदकम् आरादूराद् सर्वथा इत्यर्थः विसृष्टं परित्यक्तं कदापि न सम्पादितं तद्राज्ञां कुलं गर्ह्यं कर्म बत तज्जीवनादिकं निन्द्यम् एवम् अत्र उच्यते। वयं धन्यतमाः इति कुतः उच्यते? गर्ह्यं कर्म इदानीं परीक्षित वर्तते किल। राज्ञा परीक्षिता गर्ह्यं कर्म आचरितं वा न वा? आचरितम्। यतः मुनीनां कृते अवमाननम् अनेन विहितमस्ति। अतः गर्ह्यं कर्म कृतम् अनेन कृतं परन्तु पाण्डवानां राज्ञां कुलं पुनः गर्ह्यं कर्म कदापि न करोति। अतः वयं धन्यतमाः महत्तमानुग्रहणशीलाः वयम्। अतएव एते ऋषयः ब्रह्मर्षयः राजर्षयः सर्वे अत्र समुपस्थिताः वर्तन्ते। अतः वयं धन्यतमाः तदेव उच्यते। अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचम् आराद्विधृष्टं बदगर्ह्यकर्म। अनन्तरम् अर्थज्ञानं सञ्जातं किल त्रिविक्रम? आम्। तस्यैव मे अस्तु अद्य परावरेशे व्यासक्तचित्तस्य गृहेष्वभीक्षणं निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो अभयमेव दत्ते। इदानीं पुनः एवं वदति सः राजा, तस्यैव मे अस्तु अद्य परावरेशे व्यासक्तचित्तस्य गृहेषु अभीक्ष्णं निर्वेदमूलः द्विजशापरूपः यत्र प्रसक्तः अभयमेव दत्ते। स्वचिकीर्षितम् इदानीं सः राजा वदति। इदानीं परावरेशे, परावरः कः? परावरेशः कः? विष्णुः, हरिः। मुक्तामुक्त प्रपञ्चस्य ईशः। परा अवर, परा इत्यस्य उत्कृष्टाः मुक्ताः,
अवराः के अमुक्ताः एवञ्च मुक्तामुक्तप्रपञ्चादपि प्रपञ्चयोः ईशः सः परावरेशः तस्मिन् हरौ परावरेशे हरौ परावरेशे हरौ व्यासक्तचित्तस्य गृहेष्वभीक्षणं हरौ व्यासक्तचित्तस्य अनुरक्तबुद्धेः मे तेषु गृहेषु अयं द्विजशापरूपः दण्डः दण्डः अभीक्ष्णम् अत्यन्तम् इत्यर्थः अलम् इत्यर्थः निर्वेदमूलः वैराग्यहेतुः अस्तु द्विजशापरूपः अयं दण्डः मम निर्वेदमूलः अस्तु मम वैराग्यसम्पादको भवतु अत्र येषु गृहेषु प्रसक्तः संसारभयमेव दत्ते येषु गृहेषु प्रसक्तः तत उच्यते यत्र येषु गृहेषु यः प्रसक्तो वर्तते तस्य संसारभयमेव दत्ते यत्र यस्मिन् भयवति प्रसक्तः अभयं मोक्षमेव दत्ते प्राप्नोति तस्मिन् हरौ इत्यर्थः तत्र उभयता पदच्छेदकरणीयः यत्र प्रसक्तः अभयमेव दत्ते इति वर्तते यत्र प्रसक्तो भयमेव दत्ते इति द्विधा पदच्छेदः यत्र येषु गृहेषु प्रसक्तः यः पुरुषः केवलं गृहदारादिषु प्रसक्तो वर्तते अनुरक्तो वर्तते तत्रैव आसक्तो वर्तते तस्य पुनः किं भवति इति चेत् भयमेव दत्ते प्रसक्तः भयमेव दत्ते सः संसार भयमेव दत्ते धृतवान् इत्यर्थः अर्थात् तस्य संसारे संसारात् भीतिः तस्य भवति तदेव उच्यते यत्र येषु गृहेषु यत्र प्रसक्तः इत्यस्य एवम् अर्थः यत्र प्रसक्तः यत्र इत्यस्य यस्मिन् भगवति प्रसक्तः यः पुरुषः वर्तते सः प्रसक्तः पुरुषः अभयमेव दत्ते अर्थात् मोक्षमेव प्राप्नोति इति अन्यः अर्थः अथवा यत्र प्रसक्तः इत्यस्य यस्मिन् हरौ प्रसक्तः सः अभयं मोक्षमेव दत्ते प्राप्नोति इत्यर्थः तस्यैव मे स्त्वद्य परावरेशे व्यासक्तचित्तस्य गृहेष्वभीक्षणं निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो अभयमेव दत्ते तदेव उक्तम् तस्यैव मे अस्त्वद्य परावरेशे ब्रह्मशापमपि वैराग्यजनकत्वेन इदानीं तस्य अभिनन्दनं करोति अयं परीक्षिते गर्ह्यकर्मण एव तस्यैव इत्यस्य अर्थक्रः मया यद्गर्ह्यं कर्म आचरितं तस्य गर्ह्यकर्मणः एव मे अस्तु परावरेशे मुक्तामुक्तनियामके हरौ विषये अभीक्ष्णं निरन्तरं सततं व्यासक्तचित्तस्य व्यासंग उपेत मनसः मे द्विजशापरूपः दण्डः गृहेषु निर्वेदमूलः अद्यैव अस्तु मम निर्वेदमूलः अद्यैव अस्तु इदा एतत्क्षणादारभ्य मम वैराग्यमेव अस्तु इति सः वदति अस्तु यतः यत्र गृहेषु प्रसक्तः इत्यस्य यः पुरुषः गृहदारादिषु वैराग्यशून्यो वर्तते पुमान् सः भयमेव धत्ते संसारात् भयमेव अथवा संसाराख्यं भयमेव सः प्राप्नोति तदेव उच्यते तेषु गृहेषु अथवा
यत्र हरौ प्रकर्षेण सक्तः यः पुरुषः अत्यन्तं हरौ एव सक्तः वर्तते तदानीम् अभयमेव दत्ते भवतः अभयं मोक्षमेव सः दत्ते प्राप्नोति तस्मिन्नित्यत्र परावरेशे हरौ परावरेशः इति पाठे द्विजशाप एव रूपं प्रतिमा यस्य सः तथा द्विजशापान्तर्गतः परावरेशः गृहेषु व्यासक्त द्विजशापान्तर्गतः परावरेशः गृहेषु व्यासक्तचित्तस्य मे निर्वेदमूलः निर्वेदजनकः अस्तु इति वा अस्माभिः योजयितुं शक्यते। अनन्तरं शापस्य अस्वातन्त्र्यं दर्शयितुं द्विजशापरूपः इति हरिविशेषणम् उक्तम् इत्यपि अस्माभिः ज्ञातव्यं भवति। तस्यैव मे त्वद्य परावरेशे व्यासक्तचित्तस्य गृहेष्वभीक्ष्णं निर्वेदमूलो द्विजशापरूपो यत्र पृथक्तो अभयमेव दत्ते तं तं मोपविष्टम् इति वर्तते। तं मोपविष्टं प्रतियन्तु विप्राः गंगा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वा दशत्वलं गायत विष्णुगाथाः। इदानीं राजा ऋषीन् उद्दिश्य एतदुच्यते। इदानीं स्व आशास्यं स्वाभिप्रायं प्रदर्शयति सः। तं मोपविष्टम् इति श्लोकद्वयेन एतद् वदति। इदानीं प्रतियान्तु आयान्तु इत्यर्थः। तत्र प्रतियान्तु इति वर्तते, उत्तर प्रतियान्तु आयान्तु इत्यर्थः। गंगा च देवी निजरूपेण प्रतियातु। गंगा च देवी निजरूपेण प्रतियातु। स्वदर्शनेन पवित्रीकर्तुं गंगा देवी अत्र शीघ्रमेव प्रतियातु। द्विजेन उपसृष्टः हरि ओम। ಹೇಳಿ ಹೇಳಿ। श्वः पारायणः प्रातः 8:00 समीचीनं समीचीनं। श्वः एकादशी। द्विजेन उपसृष्टः प्रेरितः तक्षकः अस्मद्भृत्यभयेन निजरूपेण अत्र तस्य आगमन असंभवात् कपटवेषः सन् अत्र आगत्य मां दशतु मां भक्षयतु इति वदति। अनेन द्विज वाक्य याथार्थ्य संरक्षणमपि स्व आशास्यं किं द्विजेन यत् शापं प्रदत्तं तत् शापमपि सत्यं भवेत् इति अयं राजा आशास्ते। तावत्पर्यन्तं यावत्पर्यन्तं तक्षकः न आगच्छति न मां दशति तावत्पर्यन्तं तावत् विष्णुगाथाः गायत। विष्णुविषयकश्लोकान् अलम् अत्यन्तं स्वरपूर्वकं मधुरं यूयं गायत। अथवा विष्णुगाथाः विष्णुविषयक श्लोकान् अथवा श्लोकानां अर्थान् अलम् गायत इति वदति। गायत इति वर्तते
अतः श्लोकानामेव गानं कर्तुं शक्यते, अर्थस्य गानं न भवति। अतः अत्र श्लोकान् गायत इत्येव समीचीनं भवति। गानं कर्तुम् अर्थस्य गानकरणं दुःशकं भवति। ज्ञातं वा त्रिविक्रमः? अतः श्लोकान् गायत। अहं श्लोकान् श्रुत्वा अर्थमहं जानामि इति दृष्ट्या श्लोकान् वदत। मधुरस्वरेण सुमधुरं श्लोकान् गायत इति वदति। तमोपविष्टं मा उपविष्टं प्रति यान्तु विप्राः इति तदेव उपयुज्यते। तत्र मा उपविष्टं प्रति यान्तु इत्यस्य अन्वयः कथं? तत्र उपविष्टं मा प्रति यान्तु, मा प्रति यान्तु इत्यस्य अर्थः कः? आयान्तु इत्येव अर्थः। मां प्रति गंगादेवी अत्र आगच्छतु, विप्राः आयान्तु इति अत्र उच्यते। यतः दौन्यनो प्रकृतमर्थं सातिशमयं गमयतः इति वर्तते। यदि नन्द्वयप्रयोगः क्रियते तर्हि विशेषरूपेण तस्य विधानं भवति इति दृष्ट्या मा प्रतियान्तु इति कथनेन अत्र तथा वक्तुं शक्यते। किमपि तत्र क्लेशः वर्तते इंटरनेट मध्ये? हरि ओम्। हरि ओम्। न न द्रष्टुं शक्यते किमपि। समीचीनं। भवतां समीचीनम्, अत्र द्रष्टुं न शक्यते। हरये नमः। तम्मा उपविष्टं प्रति यान्तु विप्राः, गंगा च देवी धृतचित्तमीशे। मया पुनः ईशे चित्तं धृतं वर्तते। विप्राः आयान्तु, गंगादेवी आयातु, द्विजोपसृष्टः द्विजेन प्रेषितः अयं तक्षकः वेषान्तरं स्वीकृतः सन् कपटवेषः सन् अत्र आगत्य कुहकः सन् अलं मां दशतु, अलं दशतु इत्यपि भवति। दशतु भक्षयतु, अनन्तरम् अलं गायत, विष्णुगाताः इति तत्र अन्वयः भवति। विष्णुगाताः पुनः विष्णुविषयकश्लोकान् अलं सुस्वरं स्वरपूर्वकं गायत इति अत्र अयं राजा वदति। तमोपविष्टं प्रति यन्तु विप्राः, गंगा च देवी धृतचित्तमीशे, द्विजोपसृष्टः कुहकस्तक्षको वा दशत्वलं गायत विष्णुगाथाः। अत्र यह एवं भवति। योऽहम् एवं महत्तमानुग्रहणे शीलः अहं तं मा इत्यस्य मां मा आवाम्नौ अस्मान्नः इति वर्तते। अतः मा इत्यस्य माम् इत्यर्थः। द्विजोपसृष्टः द्विजकुमारेण प्रेरितः तक्षकः कुहकः वेषान्तरं धृत्वा सः सर्पजातिविशेषः कुहकः तक्षकः दशतु भक्षयतु। युष्माभिः एतत् कर्तव्यं तदा अतः किं कर्तव्यं? यूयं देवकीनन्दनम् इत्यादिकाः विष्णुविषयाः गाथाः चरणत्रयाद्युपलक्षितान् श्लोकान् अलं देहवियोगपर्यन्तम्, अलं नाम तावत्पर्यन्तं, मम देहवियोगपर्यन्तं गायत, उत्तमस्वरैः गायत इत्यन्वयः। न केवलम् अस्मिन् जन्मन्येव हर्यादौ मनोरथिप्रसङ्गः अपितु जन्मान्तरेऽपि प्रार्थयते इति पुनः वदति। पुनश्च भूयात् भगवत्यनन्ते रतिप्रसङ्गश्च तदाश्रयेषु महत्सु यां याम् उपयामि दृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः।
एतद् वक्तव्यं वा पुनश्च भूयात् भगवत्यनन्ते अनन्तरं वदति इदानीम् एतस्मिन् जन्मनि इदं यत् जन्म इदानीं मया धृतम् एतत् मदीयं जन्म इदानीं समाप्तं भवति एतस्मिन् जन्मनि भवन्तः मत्पुरतः एव वर्तन्ते भवन्तः सर्वे अतः इदानीं यावत्पर्यन्तं मरणं न आवृणोति न माम् आक्रमति तावत्पर्यन्तं विष्णुविषयकश्लोकान् भवन्तः गायत इति एतदुक्तम् अनन्तरं किं जन्मान्तरे अनावश्यकं वा इति चेत् तदुच्यते स्वस्य जन्मान्तरप्राप्तावपि विष्णौ तद्भक्तेषु च रतिः भवेत् इति प्रार्थनां करोति पुनश्च इति यां यां सृष्टिं जनिम् उपयामि तत्र सर्वत्रापि पुनश्च भूयात् भगवत्यनन्ते रतिप्रसङ्गश्च तदाश्रयेषु महत्सु यां याम् उपयामि सृष्टिं यां यां सृष्टिम् उत्तरत्र अहम् उपयामि अर्थात् यत् अहम् उत्तरत्र स्वीकरोमि तत्र सर्वत्रापि पुनः भूयात् अनन्ते भगवती श्रीकृष्णे मम रतिः अस्तु अनन्तरं तदाश्रयेषु भगवन्तं ये आश्रयन्ति ब्राह्मणाः ज्ञानिनः महत्सु उत्तमेषु मम पुनः प्रकृष्टः संगः प्रसंगश्च भवेत् प्रकृष्टः संगः मम भवेत् इति वदति स्नेहतारतम्यानुसारेण मम भक्तिरस्तु समेषु महत्सु प्रसंगः भवेत् इति उक्तम् अनन्तरं मैत्र्यस्तु मैत्र्यस्तु इति वर्तते समेषु ये मत्समानाः वर्तन्ते राजानः भगवद्भक्ताः तेषु पुनः मम मैत्री अस्तु इति मित्रता मम भवेत् अन्यस्मिन् जन्मनि नीचेषु मम दया अस्तु इत्यपि अस्माभिः ग्राह्यम् नीचयोनि अकस्मात् मम आगामिनि जन्मनि यदि नीचयोनिः भवेत् तदा किं करणीयम् इति चेत् नीचयोनि प्राप्तौ द्विजेभ्यः तदेव उच्यते द्विजेभ्यः हरिभक्ति प्रवणेभ्यः नमः प्रह्वीभावः अस्तु तेषु मम सेवा अधिकारः भवेत् इति सः इदञ्च प्रार्थनं स्वस्य अयं चरमदेहः इति अज्ञानात्वा सः वदति अयमेव चरमदे यद्यपि परीक्षित् वर्तते तस्य अयमेव चरमः देहः सः अनन्तरं मुक्तिमेव आप्तवान् परन्तु अज्ञानाद्वा अथवा ज्ञानेपि कलौ जातोऽस्मि देवेश इत्यादि ब्रह्मवाक्यवत् लोकशिक्षार्थं वा सः इदानीम् एवं वदति पुनः अतः पुनश्च भूयात् भगवत्यनन्ते रतिप्रसङ्गश्च तदाश्रयेषु महत्सु यां याम् उपयामि दृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः सः वदति भूयात् पुनश्च भूयात् पुनश्च यां यां सृष्टिम् अहं जनिम् उपयामि स्वीकरोमि सर्वत्र तत्र सर्वत्र सृष्टौ पुनः भूयः मम एतस्मिन् जन्मनि इव तदाश्रयेषु ये महत्तमाः पूज्याः पूजनीयाः वर्तन्ते भगवद्भक्ताः हरिमेव आश्रिताः ये जनाः सन्ति तेषु
महत्सु च मम रतिः भगवती मम रतिः भवेत् भक्तिः भवेत् तेषु प्रसङ्गः भवेत् प्रकृष्टसङ्गः भवेत् महात्मनां सङ्गः भवेत् अनन्तरं सर्वत्र मत्समानेषु मैत्री अस्तु अनन्तरं यदि नीचयोनिं यदि अहं प्राप्स्यामि उत्तरत्र तदानीं द्विजेभ्यः नमः अस्तु द्विजानां कृते नमस्कारकरणं नमनम् अस्तु अर्थात् पृथ्वीभावः मम भवेत् इति सः इदानीम् आर्तः सन् एतत् सर्वं वदति पुनश्च भूयात् भगवत्यनन्ते रतिप्रसङ्गश्च तदश्रयेषु महत्सु याम् उपयामि दृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राजा व्यवसाययुक्तः प्राचीनकाग्रेषु कुशेषु धीरः अनन्तरम् उदन्मुखो दक्षिणकूल आस्ते समुद्रपत्न्या स्वसुते न्यस्तभारः इति वर्तते अत्र विष्णुपद्यां प्रायोपवेशं चकार इति पूर्वमुक्तं तत्रापि स्थलविशेषं सूतः वदति गङ्गानदी बहुदूरं तावत् प्रवहति तत्र गङ्गानद्याः तीरे अयं प्रायोपवेशं स्वीचकार इति उक्तं कुत्र इति स्थलविशेषस्य इदानीं प्रदर्श्यते व्यवसाय इति स्म राजा व्यवसाययुक्तः इति राजा एवं प्रकारेण राजा व्यवसाययुक्तः निश्चययुक्तः सन् प्राचीनकाग्रेषु अर्थात् प्राक् अग्रेषु कुशेषु आस्ते कुशान् निक्षिप्य दर्भाः विकीर्य प्रागग्रभूताः अग्रभूतान् दर्भान् विकीर्य तदुपरि सः उपविष्टवान् किमपि उत्तमम् आसनं अहं राजा अस्मि इति किमपि उत्तमम् आसनं स्वीकृत्य न उपविष्टवान् भूमौ एव दर्भान् विकीर्य तदपि कीदृशाः ते दर्भाः प्राचीन अग्रभागाः प्रागग्रभागाः दर्भाः यतः भागवते उत्तरत्र उच्यते प्राचीनबर्हिः इति कश्चित् राजा आसीत् इति उच्यते प्राचीनबर्हिः कुतः दर्भाणाम् अग्रभागं प्राक् दिशि भवेत् तथा कृत्वा यागादिकं सः चकार इति वर्तते अतः प्रागग्रभागान् दर्भान् विकीर्य तेषु अयं राजा उपविष्टः मंगलकार्येषु दर्भाग्रभागाः प्राग्दिशि भवेत् अमङ्गलकार्येषु पुनः इदानीं कुणपः वर्तते शवः वर्तते शवस्य पुनः भूमौ यदि अवस्थापनं करणीयं तदानीं शवस्य शिरप्रदेशः दिग्भागः भवेत् दिग्भागे शवस्य शिरः भवेत् तदानीं शवस्य अधोभागे पुनः दर्भाः निक्षेपणीयाः ते दर्भाः पुनः दक्षिण अग्रभागाः भवेत् एवञ्च दक्षिण अग्रभागान् दर्भान् विकीर्य तदुपरि पुनः तिलान् विकीर्य तदुपरि शवस्य स्थापनं कर्तव्यम् इति वर्तते इदानीं पुनः भागवतादिश्रवणं करोति किल हरिगाथाः गायत इति उक्तवान् अतः अयं मङ्गलप्रसङ्गः वर्तते अतः प्रागग्रभागान् दर्भान् निधाय तदुपरि अयम् उपविष्टवान् इत्युक्तम् इति स्म राजा व्यवसाय प्राचीनकाग्रेषु कुशेषु धीरः
प्राचीनक प्राचीनः प्राचीनं प्राचीनकं समानं प्राचीनक अग्रेषु कुशेषु प्राचीनकाग्रेषु अर्थात् प्रागग्रेषु कुशेषु आस्ते आसीत् समुद्रपत्न्या इति वर्तते तत्र समुद्रपत्न्याः समुद्रपत्नी का गंगा एवञ्च समुद्रपत्न्याः गंगायाः स्वसुते तदा उच्यते गंगायाः दक्षिणे कूले आस्ते सः दक्षिणे कूले अयं राजा दक्षिणदिग्भागे दक्षिणतीरे अस्य स्थितिः उच्यते कुत्र उपविष्टवान् इत्यस्य गंगायाः दक्षिणे कूले अस्य स्थितिः उक्तम् अनन्तरं तत्र उच्यते न्यस्तबारः इति वर्तते स्वसुते न्यस्तबारः तस्य सुतः कः जनमेजयः जनमेजये न्यस्तबारः न्यस्तः बारः येन सह न्यस्तबारः बारो नाम राज्यभारः न्यस्तः राज्यभारः येन सह न्यस्तबारः अयं स्वसुते न्यस्तबारः सन् समुद्रपत्न्याः दक्षिणे कूले सः आस्ते विष्णुपद्यामेव प्रायोपवेशः उक्तः अतः इति स्म राजा व्यवसाययुक्तः प्राचीनकाग्रेषु कुशेषु धीरः उदन्मुखो दक्षिणकूल आस्ते समुद्रपत्न्याः सुसुतेन्यस्तबारः एवञ्च अयं परीक्षित् राजा एवं कृतवान् वर्तते विष्णुपद्यां प्रायोपवेशं चकार इत्युक्तं तत्र स्थलविशेषः नैव पूर्वम् उपदिष्टः नैव सूचितः अतः इदानीं तदपि उच्यते समुद्रपत्न्याः गंगायाः दक्षिणे कूले उदन्मुखः सन् सः आस्ते कुत्र आस्ते सः प्राचीनकाग्रेषु कुशेषु धीरः प्राचीनभागे दर्भाणाम् अग्रभागः यथा भवेत् तथा दर्भान् विकीर्य तदुपरि कुशेषु अयं धीरः इति वर्तते धीरशब्दस्य प्रयोगः कुतः यद्यपि अयं राजा वर्तते परन्तु इदानीं परीक्षित् राजा सर्वमपि विसृष्टवान् स्वसुते न्यस्तबारः जनमेजये राज्यभारं सः न्यस्तवान् वर्तते अनन्तरम् अयं धीरः इत्युच्यते धीरशब्दस्य व्याख्यानं सर्वत्र एवं कृतं वर्तते वीरः धीरः यः प्रारब्धस्य अन्तगमयत्वं वीरत्वं धीरत्वं नाम इन्द्रिय यदा धीरत्वं नाम किं विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः अस्माकं मनसः विकारमादातुं ये विषयपदार्थाः अस्मत्परितः वर्तन्ते तत्रैव वर्तन्ते तथापि अस्माकं मनः यदि न चलति तर्हि सः स तु पुरुषः धीरः इत्युक्तः विकारहेतौ सति येषां चेतांसि न विक्रियन्ते स एव धीरः इत्युक्तम् अतः इदानीं राज्याय कोशादिकं सर्वमपि वर्तते परन्तु तत्सर्वं त्यक्त्वा निर्वेदमूलः अयं धीरः राजा उदन्मुखः सन् समुद्रपत्न्याः गंगायाः दक्षिणे कूले स्वसुते न्यस्तबारः सन् सः आस्ते इति स्म राजा व्यवसाययुक्तप्राचीनकाग्रेषु कुरेषु धीरः उदन्मुखो दक्षिणकूल आस्ते समुद्रपत्न्याः स्वसुते न्यस्तबारः हरे नमः श्रीकृष्णार्पणमस्तु पुनः हरे नमः हरे नमः Ayun po. हरे नमः नाम कीर्ति तुलसी
ಹರೇ ನಮಃ.